Hey everyone, Jay Jagannath. Welcome to Sabnam କି ଦୁନିଆ। ତ ଫ୍ରେଣ୍ଡସ୍, ଆଜି ହେଉଛି ଆମର ମହାଳୟା ଶ୍ରାଦ୍ଧ ବା କେହି କେହି ଏହାକୁ ମଉଳା ଶ୍ରାଦ୍ଧ ବି କହନ୍ତି। ତ ସେଥିପାଇଁ ପୁରା ପ୍ରିପାରେସନ୍ ଚାଲିଛି, ମାନେ ଘର ସଫାସଫି ଚାଲିଛି, କାହିଁକିନା ଏଇଠି ଶ୍ରାଦ୍ଧ ହେବ। ଆଉ ମହାଳୟା ଶ୍ରାଦ୍ଧରେ ତ କେତେ କାମ ଆପଣମାନେ ଜାଣିଥିବେ। ଆମ ଘରେ ତ ବୋଧେ 15 ଦିନ ଆଗରୁ ସବୁ କାମ ଷ୍ଟାର୍ଟ ହେଇଯାଏ, କାହିଁକିନା ଏଇଟା ବର୍ଷକେ ଥରେ ଏମିତି ପ୍ରକାର ଗୋଟେ ଶ୍ରାଦ୍ଧ ଦିଆଯାଏ ଯେ ଆପଣଙ୍କ ଘରେ କିଛି ବି ଗୋଟେ ଜିନିଷ ଅପରିଷ୍କାର ରହିବନି। ଛୋଟଠୁ ଛୋଟ ଜିନିଷକୁ ପରିଷ୍କାର କରାଯାଏ। ତ ଏବେ ଚାଲନ୍ତୁ ଦେଖିବା ଆମେ ଆମ ମହାଳୟା ଶ୍ରାଦ୍ଧ ଆମ ଘରେ କେମିତି ହେଲା। ଏଗୁଡି ପିଢା ପିଢା ପିଢା, ଆମ ସାଧାରଣତଃ ତମର ପିଢାଟା ଆଗ ହେଇଯିବ। ତ ଏବେ ଚାଲନ୍ତୁ ପିଢ଼ା ଗୁଡ଼ିକୁ ଭଲସେ ଧୋଇଦେବା, କାହିଁକିନା ବିନା ଧୋଇକି ଯଦି ଘରକୁ ପିଢ଼ା ନେଲି, ତାପରେ ମମିଠୁ ଗାଳି ଶୁଣିବା ସୁନିଶ୍ଚିତ। ତ ସେଥିପାଇଁ ବାହାରୁ ବାହାରୁ ପିଢ଼ା ଧୋଇକି ଏକାଥରେ ଘରକୁ ନେଇକି ଯିବା। ଘର ପୁରା ଧୁଆଧୁଇ ହେଇ ପୁରା ଚକାଚକ ହେଇଯାଇଛି, ଯେହେତୁ ଆଜି ଶ୍ରାଦ୍ଧ ପଡ଼ିବ। ସବୁ ଜିନିଷ ଆରେଞ୍ଜମେଣ୍ଟ ବି ଚାଲିଛି। ଭାଇନା ବି ଏବେ ଆସିକି ପହଞ୍ଚିଯିବେ ଶ୍ରାଦ୍ଧ ପକାଇବା ପାଇଁ। ମାଟି ଲାଗିଥିଲା ଲୋ। ଫ୍ୟାନ୍ଟା ବନ୍ଦ କରିଦିଅ। ଏବେ ଭାଇନା ଆସି ସାରିଲେଣି। ତ ଶ୍ରାଦ୍ଧ କାର୍ଯ୍ୟ ଆରମ୍ଭ ହେବା ପୂର୍ବରୁ ଯେଉଁ ସବୁ କାର୍ଯ୍ୟ ଗୁଡ଼ିକ ଥାଏ, ସେଗୁଡ଼ାକ ଭାଇନା କରନ୍ତି। ତ ଭାଇନା ତାଙ୍କ କାମରେ ଲାଗି ପଡ଼ିଛନ୍ତି। ତ ଭାଇନାଙ୍କ କାମ ସରିଲା ପରେ ଫାଇନାଲି ଆମ ଶ୍ରାଦ୍ଧ କାର୍ଯ୍ୟ ଆରମ୍ଭ ହେବ। कदम्ब मालिनी कृष्ण ध्यायते नाश दुर्गति। ॐ विष्णु हर विष्णु विष्णु गङ्गेश्च जमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेषु सन्निधे कुरु कुरुक्षेत्र गया गंगा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि महालय श्राद्ध संकल्प काले भवन्ति। गंगाद्य सावित्री त्राय गच्छ। ଟିକେ ତାର ପାଣି ପାଖକୁ ଟେକି ନେଇ ଆସିଲୁ। ଗଙ୍ଗାଦ୍ୟ ସାବିତ୍ରୀ ତ୍ରାୟ ଗଚ୍ଛ। ହାତରେ ଧର, ଦେବୀ ହାତରେ ଧର। ओम विष्णु हर विष्णु हर विष्णु शुक्लां वरधर विष्णु शशिवर्णं तच्छुरभुजं प्रसन्नं वरदनं धायं सर्वविघ्न प्रशान्तये श्रीमृत्युसकलकल्याणं भारजनचित्रदायवति पुरुषोत्तमजा नित्यं व्रजामि शरणं हरिशङ्खचक्रगदापाणि द्वारिका निलेशितो ଗୋବିନ୍ଦ ପୁରୁଷଙ୍କଳ୍ପं। ତ ଏଇ ଡାଏରୀଟିରେ ମମି ଆମର ସବୁ, ମାନେ ତିନି ପିଢ଼ିଙ୍କ ନାଁ କୁହାଯିବ, ମାନେ ନିଜର ତିନି ପିଢ଼ି, ବାକି ମାମୁଁ ଘର ତିନି ପିଢ଼ି ଦରକାର। ତ ସବୁବେଳେ ଶ୍ରାଦ୍ଧ ଦେଲା ବେଳକୁ ଭୁଲି ଯାଆନ୍ତି, ତ ସେଥିପାଇଁ ମମି ଏଥିରେ ଲେଖିକି ରଖିଦେଇଛି। ते ସମ୍ପାଦତାୟ ମସ୍ତୁ। ତାଙ୍କୁ ଦେଇଦିଅ ପାଣି। ଏଷୋହ ମୟଶ୍ଚ ଶ୍ରାଦ୍ଧ କର୍ମାଣି ବିଶ୍ୱପତନାଙ୍ଗ ହରାତ୍ର ପାର୍ଶ୍ୱ ଈଶାଣ ମୈଶାଣ ସର୍ବରୁ ଆଦିତ୍ୟ ମାତୃଲୋକାୟ ପୁଷ୍ପାଣି। ତ ଏବେ ଚାଲିଛି ପିଣ୍ଡ ଚକଟା ହେବା ପାଇଁ ଯେଉଁ ସବୁ ଜିନିଷ ଦରକାର, ମମି ତାକୁ ସବୁ ଆରେଞ୍ଜ କରୁଛି। ତ ପିଣ୍ଡ ଚକଟାରେ ଯାହା ଯାହା ପଡ଼ିବ, ସବୁ ଜିନିଷ ମମି ଆରେଞ୍ଜ କରିକି ନେଇ ଥୋଇଲେ ସେଇଟା ସେଇ କାମରେ ଲାଗିବ, କାହିଁକିନା ଏଇଟା ତ ହେଲା ମୋଷ୍ଟ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଜିନିଷ ପିଣ୍ଡ ଚକଟାଟା। ତ ମମି ନେଇକି ସେଠି ଥୋଇଦେବ, ଦେନ୍ ଭାଇନା ପିଣ୍ଡ ଚକଟିକି ୟାକୁ କାମରେ ଲଗେଇବେ। ओम देवान सुरंतान देवसनतमसि देव तत्र नमस्कार ध्वनि शौचपुरी सतुदास पिण्डो आसनं सदा नमः। পিণ্ডটা দিও গোড়া গোড়াই দিও। তাও কমিয়ে দেন। ओम जेचा सुदे कोळे पितृलुप्त पिंड दधिक्रिये जेचा सुदे कायक गुण पीचास रक्षास धाम तु धानं च स एषो विकर्ण भागत वंशदार नमः विकर्ण एष वियुक्त वंशदार नमः। आता চিত্র বেলার বাড়ি পান টিকে দিতে উষাগ্রে উদকর্ণ নমঃ। বাম্যদাनं ভূম্য নিপাত চৌঠাড়ু পিঠাটো কাঢ়। ପକେଇବି କି ଆଣ୍ଠୁ? ହଁ, ବାମ୍ୟ ଦାନ ବାଁ ପଟ ଅଣ୍ଟାରେ ମାର। 6ଟା ପିଣ୍ଡ କରିବ ଯୋଉଟା ରହିବ। ओम उषंत स्मान मह उषरं शब्दावह पितृ हविषे देवे वत्सस गोत्रस्य अस्मन पितृ सुरेंद्र दास एष पिंड तुभ्यं सदा नमः। हातराबाड़ी देश पटे लेप भाग तस्मै सदा नमः। टोपाटे दे कुशाग्रे उदक नमः। बस। ओम एतेषु पितृदेवा देवासो पितृगुणः वत्सस गोत्रस्य अस्मन पितृ पितामह नटवरदास एष पिंड तुभ्यं सदा नमः। हातराबाड़ी देश पटे लेप भाग तस्मै सदा नमः। कुशाग्रे उदक नमः। एतेषु पितृदेवा देवासो पितृगुणः वत्सस अस्मन् पितृपिता प्रपितामह भाजीदास एष पिंड तुभ्यं सदा नमः। लेपभाग तस्मै सदा नमः। कुशाग्रे उदक नमः। हातरे पानी पकी देश। एतेषु मातृदेव्य देवा देवासो मातृपुनः धर्म भद्रस्य गोत्रस्य अस्मन् मातामह भद्रस्य गोत्रस्य अस्मन् मातामह सनातन दास एष पिंड तुभ्यं सदा नमः। हातरावळी लेप भाग तस्मै सदा नमः। कुशाग्रे उदक नमः। भद्रस्य गोत्रस्य अस्मन् मातामह कुलमणिदास एष पिंड तुभ्यं सदा नमः। हातरावळी लेप भाग तस्मै सदा नमः। कुशाग्रे उदक नमः। एतेषु मातृदेवा देवासो मातृपुनः भद्रस्य गोत्रस्य अस्मन् प्रमातामह हरिबन्धुदास एष पिंड तुभ्यं सदा नमः। लेपभाग तस्मै सदा नमः। कुशाग्रे उदक नमः। वत्सस गोत्र अस्मन् पितृ सुरेन्द्रदास पिण्डोपरं सुदान वत्सस पितृ नटवरदास पिण्डोपरं वत्सस गोत्र अस्मन् पितामह बलिदास पिण्डोपरं सुदान फुल टिके। ओम वत्सस गोत्र अस्मन् पितृ सुरेन्द्रदास पिण्डोपर पुष्पं सुदान वत्सस पितामह नटवरदास पिण्डोपर पुष्पं सुदान वत्सस पितामह बाजीदास पिण्डोपर पुष्पं सुदान नमः। नमस्कार कर अग्रधने शौच परि पितृव्याधि भवतं भवतव्यो मयाश्च श्राद्ध कर्माणि। फुल ओम भद्रस्य गोत्रस्य अस्मन् पितृ सनातन दास पिण्डोपर पुष्पं सुदान पितामह कुलमदास पिण्डोपर पुष्पं सुदान हरिबन्दास पिण्डोपर पुष्पं सुदान नमः। नमस्कार कर अग्रधने शौच परि सततं पितृव्याधि भवतं भवतव्यो मयाश्च श्राद्ध कर्माणि भद्रस्य पुष्पं गन्धं सदा नमः। आरो टिके भोग ऐश्वर्याय ब्रह्मणे नमः। आवाहन संस्थापन सन्निधान सन्निरोधन सकलीकरण ज्ञानमुद्रा महामुद्रा पद्ममुद्राय नमः। ओम उषं तस्मान् धीमः उषणं सप्तावह पितृ न विशदेवे वत्सस गोत्र नैवेद्यं खाली बोलियो वत्सस अस्मन् पितृ सुरेन्द्रदास वत्सदास नटवरदास सत्यवादासस्य एतैतेषु बाजीदासस्य एतेषु मातृदेवा देवास मातृपुन भद्रस्य गोत्रस्य अस्मन् मातामह सनातनदास मातामह कुलमदास मातामह हरिबन्दास माता एतानि षड्पुरुषाणि पिण्डकल्पितं लोककल्पितं यथाव्यो तस्मै नैवेद्यं सदा नमः। नैवेद्यार्थ पांडी देव दियो अमृतं सदा नमः। फुलटा पकाई दियो। ओम प्राणाय स्वाहा अपानाय स्वाहा गच्छ पितृलोकाना स्वस्थाने गच्छ मातृलोकाना स्वस्थाने गच्छ ग्रामदेवता पिंड उद्देश्य उद्राणी उठे दियो फुलटी उठे दियो संगे दियो। ओम पिंड उद्देश्य उद्राणी। ଏସବୁ ସବୁ ତୋଳି ଦିଅ। ସୂର୍ଯ୍ୟାୟ ସ୍ୱାହା, ସୂର୍ଯ୍ୟାୟ ସ୍ୱାହା, ସୂର୍ଯ୍ୟାୟ। ସବୁ ପାଣି ଅଜାଡ଼ି ଦିଅ। ନମସ୍କାର କର। ନମ ସବିତ୍ରେ ଚକ୍ଷୁଷେ ବିରଞ୍ଚି ନାରାୟଣାୟ ଶଙ୍କରାତ୍ମାୟ ନମୋ ନମୋ ଅଜିତ୍ୟୋ କେଶବ ବିଷ୍ଣୁ ହରିଚକ୍ର ଜନାର୍ଦନ ନାରାୟଣାୟ। ଆସ। ଏବେ ଟାଇମ୍ ଆଶୀର୍ବାଦ ଚାଉଳର। ତ ଏବେ ଭାଇନା ଆମ ଉପରେ ଆଶୀର୍ବାଦ ଚାଉଳ ପକାଇବେ ଏବଂ ତାପରେ ଆମେ ଭାଇନାଙ୍କଠୁ ଆଶୀର୍ବାଦ ନେବୁ। ଶତ୍ରୁଣା ମିତ୍ରୁଣା ଶାନ୍ତୁ, ମିତ୍ରୁଣା ଉଦୟସ୍ତ ଅବ୍ୟାଧୀନା ଶରୀରେଣ ପ୍ରିୟତେ ମନୁଷ୍ୟା ଶାନ୍ତୁ। ଧନ୍ୟ ଧାନ୍ୟಂ ଧରା ଧର୍ମଂ କୃତି ମାହି ଯଶସ୍ରಂ। ଶ୍ରୀଭଗବତ୍ପ୍ରସାଦ ପରିପୂର୍ଣ୍ଣମସ୍ତୁ। ରାଗं ପ୍ରଜାନା ଶାନ୍ତିର୍ଭବତୁ। ସର୍ବେ କୁଟୁମ୍ବା ସୁଖିନା ଭବତୁ। ଶୁଭಂ ଭବତୁ, ଶୁଭಂ ଭବତୁ। ସର୍ବାରିଷ୍ଟ ଶାନ୍ତି ଧନ ଜନକ। ଧର୍ମଂ କୃତି ମାହି ଯଶସ୍ରଂ। ପ୍ରସାଦ ପରିପୂର୍ଣ୍ଣମସ୍ତୁ। ଐଶ୍ୱର୍ଯ୍ୟಂ ଧନ ଜନ ଗୋପଲ ଧନବାନ ସର୍ବା। କିନ୍ତୁ ଭାଇନା ଏଠି ଖାଇକି ଗଲା ପରେ, ମାନେ ବ୍ରାହ୍ମଣ ଭୋଜନ ପରେ, ଆମେ ତିନି ଜଣ ଏଠି ବସି ପଡ଼ୁଛୁ ବ୍ରାହ୍ମଣ ଭୋଜନ କରିବା ପାଇଁ। ତ ଏଥିରେ ଆଉ ଖିଲାପ ନାହିଁ।